स्वाहा महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रोक्ष्ये शत्रूणां भयवर्तिनी वारादिं विहार स्वाहा प्राच्यां रक्षतु मां हैन्द्री आग्नेया अग्निदेवता दक्षिणे वधु वाराही नैऋत्यां गद्गदारिणी वारादिं विधात स्वाहा प्रतीक्ष्यां वारुणी रक्षेत् वायव्यां मृगवाहिनी रक्षेदुदिच्यां गौबेरी ईशान्यां शूलधारिणी वारादिं विधात स्वाहा ऊर्ध्वं ब्रह्माणि मे रक्षेत् अधस्था वैष्णवी तथाः एवं दशदिशो रक्षेत् चामुण्डा च भवागण वारादिं विधात स्वाहा जया मे सक्रतो पातु विजयावादवृक्षदाः अजिता वामवास्वेतु दक्षिणे सावराचिताः वारादिं विहाद स्वाहा शिखामुख्येधीनि रक्षेत् उमा मूर्तिनि व्यवस्थिता मालाधरिललाडे च प्रभो रक्षे यशस्विनी वारादिं विहाद स्वाहा त्रिनेत्रादाप्रोर्मध्ये यमकण्डा च नासिके शङ्गिनी चक्षुषोर्मध्ये श्रोतयोर्विन्द्यवासिनी वारादिं विहाद स्वाहा कपालो कालिका रक्षेत् कर्णमूले तु साङ्करीः नासिकायां सुगन्धा च उत्रोष्टे च चर्चिका वारादिं विहाय स्वाहा अधरे समृद्धिकला जिह्वायां तु सरस्वती दन्ता रक्षति कौमारे कण्डदेशे तु चण्डिके वारादिं विहाय स्वाहा कण्डिकां चित्रकण्डे च महामाया च कालिके कामाक्षि शिवं रक्षेत् वाचं मे सर्वमङ्गला वारादिं विहाय स्वाहा ग्रीवायां पत्रकाली च वृक्षवंशे च मुद्गरी नीलग्रीवावति कण्डे च नलिकानलकूपरि वारादिं विहाय स्वाहा खड्गधारिणो स्कन्दो बाहुवे वज्रधारिणि हस्तयोदण्डे रक्षेत् अम्बिका साम्बुले च वारादिं विहाय स्वाहा जगां शूलेश्वरि रक्षेत् कुसौ रक्षेत् शूलेश्वरि स्तनो रक्षेत् महादेवी मना शोकविनाशिनी वारादिं विहाय स्वाहा हृदये ललिता देवी उदरे शूलधारिणि नाभौ च रामिणी रक्षेत् उद्यं मुख्येश्वरि तथा वारादिं विहाय स्वाहा भूतनागमुखामेत्रं कुदे महिषवागिनी घट्टाय भगवती रक्षेत् जानुनी विद्यवासिनी वारादिं विहाय स्वाहा जङ्गे महाबले रक्षेत् जान्मध्ये विनाशने हृदये नारसंगीस वादवृत्तोदसि वारादिं विहाय स्वाहा पादाङ्गुलिसे रक्षेत् पादास्थलवासिनी नखान्तसकराणि च केशां शैवोर्धकेशिनी वारादिं विहाय स्वाहा रोमभूमि सुकौमारी ध्वजं वागीश्वरि तथा रक्तपञ्चावसां मांसां अस्ति वेदांसि पार्वती वारादिं विहाय स्वाहा अन्त्राणि कालरात्रि च वृत्तिं च भुवनेश्वरि रत्नावति रत्नकोशकमे चूडामणिस्तथा वारादिं विहाय स्वाहा ज्वालाभैरक ज्वाला वेद्या सर्वसन्तुषि शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरि तथा वारादिं विहाय स्वाहा अहङ्कार मनोवृत्ति रक्षेत् सर्वधारण्य वज्रहस्ते रक्षेत् वज्र कल्याण शोभना रसे रूपे च स्कन्धे च स्वदे च युगले सप्तम चैव रक्षे नारायणि सदा वारादिं विहाय स्वाहा आयुरक्षते वाराहि धर्मं रक्षतु वैष्णवी प्राणापानो तथा व्यानं समामेधानमेव च वारादिं विहाय स्वाहा यथा कीर्तिं च लक्ष्मी च धनं विद्यां च लक्ष्मी गोत्रयन्त्राणि मे रक्षेत् वसुन्ने रक्षतन्दिके वारादिं विहाय स्वाहा पुत्रा रक्षेत् महालक्ष्मी भार्या रक्षेत् वैष्णवी बन्धानं सुपदे रक्षेत् मार्गं क्षेमकरे तदा वारादिं विहाय स्वाहा मार्गं क्षेमकरे रक्षेत् विजया सर्वत्र स्थिता वारादिं विहाय स्वाहा रक्षकीटं दानं वज्रं कवचेन तत्सर्व रक्षते देवी जयन्ति पापनाशे वारादिं विहाय स्वाहा पदमे गमच्छेत् यदुच्चेत् कपात्मने कवचेन वृदानित्यं यत्र यत्रैव गच्छति वारादिं विहाय स्वाहा तत्र तत्रात्र लाभस्य विजया सर्वकामिका यं यं चिन्तयते कामं तन्न प्राप्नोति निश्चितं वारादिं विहाय स्वाहा परमेश्वरि पदलं प्राप्ते भूतले भुवाने नृपयो जायते पद्य संक्रामित अपराजिता वारादिं विहाय स्वाहा त्रैलोक्य भवेत् पूजा कवचेन वृतभूमनिदं तु देव्या कवचं देवानामापि दुर्लभ वारादिं विहाय स्वाहा यपणे प्रयोगो नित्यं सर्वयान्विता दैवी कलभवेदस्य त्रैलोक्य अपराजिता वारादिं विहाय स्वाहा देवेव सर्वसंसार अपमृत्युविवर्जिता गच्छन्ति व्याधते सर्वे लूदा विश्वकोटघातयाः वारादिं विहाय स्वाहा ताम्रगङ्गं चापि रसं चापि अभिषाराणि सर्वाणि मन्त्रयन्त्राणि भूतले वारादिं विहाय स्वाहा भूसरा गोचर चैव जलदा जलपदेशिका जगता कुलजा माला तागिनी शागिनी तदा वारादिं विहाय स्वाहा। अंतरिक्षरागौरी डाकिनी च महाबले ग्रहभूत पिशाच यक्ष गंधर्व राक्षसा वरादिन्गाज स्वाहा ब्रह्म राक्षसा वेतालः कूष्माण्ड भैरवादया नच्चन्द दर्शनाथस्य कवचेन कृत समस्ते वारादिन्गाज स्वाहा मनोनदीर्भवेद्राज्ञा तेजावृद्धिकरं करो यशसावर्तते सोऽपि कीर्तिमण्डित भूतले वारादिन्गाज स्वाहा जमे सप्तसदि कृत्तादिकवचं पुरा यावद्भूमण्डलं दद्ये शैलपरगानन वारादिन्गाज स्वाहा दावदिष्टति वेदिन्या सन्तति पुत्रपुत्रे एकान्त परमं स्थानं ये सुरैः दुर्लभ ब्राह्मणोति पुरुषाणित्य महामाया प्रसादतः वरादिन्गाज स्वाहा लभते परमं रूपं शिवेन सह मोदते। ॐ ऐं ह्रीं श्रीं चामुण्डाय रूपिण्याय वारादिन्गाज स्वाहा। ॐ ऐं ह्रीं क्लीं चामुण्डादर्चे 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 स्वाहा। चामुण्डिरूपिण्याय वारादिन्गाज स्वाहा। अस्मिन् वारादिन्गा देवी नमो नमः इति मूलमन्त्रेण आहुतित्रयो दत्त्वा ॐ ऐं ह्रीं श्रीं ऐं ह्रीं सौं ऐं ह्रौं ऐं ॐ नमो भगवते वार्दालि वार्दालि वारागि वारागि वरागमुखि वरागमुखि अन्धेन्द्रि नमः अन्धेन्द्रि नमः जम्बे जम्बिनि नमः मोघे मोघिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रतिष्ठां सर्वेयां सर्वभाष्यचक्षुः शीघ्रमच्चम ऐं क्लौं ऐं डग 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 हुं फट् स्वाहा। ॐ ऐं क्लीं श्रीं ऐं क्लीं सौं ऐं क्लौं ऐं ॐ नमो भगवते वार्तालि वार्तालि वारागि वारागि वरागमुखि वरागमुखि अन्धेन्द्रि नमः अन्धेन्द्रि नमः जम्बे जम्बिनि नमः मोघे मोघिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रतिष्ठानां सर्वेया सर्वभाष्यचक्षुः शीघ्रमच्चम ऐं क्लौं ऐं डग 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौं ऐं क्लौं ऐं ॐ नमो भगवते वार्तालि वार्तालि वारागि वारागि वरागमुखि वरागमुखि अन्धेन्द्रि नमः अन्धेन्द्रि नमः जम्बे जम्बिनि नमः मोघे मोघिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रतिष्ठानां सर्वेयां सर्वभाष्यचक्षुः शीघ्रमच्चम ऐं क्लौं ऐं डग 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौं ऐं क्लौं ऐं ॐ नमो भगवते वार्तालि वार्तालि वारागि वारागि वरागमुखि वरागमुखि अन्धेन्द्रि नमः अन्धेन्द्रि नमः जम्बे जम्बिनि नमः मोघे मोघिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रतिष्ठानां सर्वेयां सर्वभाष्यचक्षुः शीघ्रमच्च ऐं क्लौं ऐं डग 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 हुं फट् स्वाहा। ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौं ऐं क्लौं ऐं ॐ नमो भगवते वार्तालि वार्तालि वारागि वारागि वरागमुखि वरागमुखि अन्धेन्द्रि नमः अन्धेन्द्रि नमः जम्बे जम्बिनि नमः मोघे मोघिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रतिष्ठानां सर्वेयां सर्वभाष्यचक्षुः गुरु गुरु शीघ्रमच्च ऐं क्लौं ऐं डग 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 हुं फट् स्वाहा। ॐ ऐं क्लौं पञ्चमी देव्यै स्वाहा दण्डनादाय स्वाहा सङ्गेताय स्वाहा समयेश्वर्यै स्वाहा समयसङ्गेताय स्वाहा वाराह्यै स्वाहा गोत्रिदेव्यै स्वाहा शिवायै स्वाहा वार्धायै स्वाहा महासेनाय स्वाहा आज्ञाचक्रेश्वर्यै स्वाहा हरिगिनी देवताय स्वाहा द्वादशनामप्रियाय लघुवाराजन्विका देवी नमो नमः स्वाहा।